वेदान्तवाक्येषु सदारमन्तः भिक्षानमात्रेण च तुष्टिमन्तः वेदान्तवाक्येषु सदारमन्तः भिक्षानमात्रेण च तुष्टिमन्तः विशोकमन्तः करणेरमन्तह, रमन्तः विशोकमन्तः कर्णे रमन्तः कौदीनवन्तः खलु भाग्यवन्तः कौदीनवन्तः खलु भाग्यवन्तः मूलं तरुः केवलमाश्रयन्त ं तरुः केवलमाश्रयन्तः पाणिद्वयं भोक्तुमत्रयन्तः कन्थामि वा श्रीमपि कुत्सयन्तः कन्थामि वा श्रीमपि कुत्सयन्तः कौपीनवन् अलुभाग्यं बंतः काउतीनं तो बंतः अलुभाग्यं बंतः देहादि भावं परिमाद्यंतः आत्मानमात्मान्यवलोकयंतः देहादि भावं परिमाद्यंतः आत्मानमात्मान्यवलोकयं नातं न मध्यं न बहिः स्मरन्तः नाटं न मध्यं न बहिः स्मरन्तः हौदीनवन्तः खलु आनन्दभावे परितुष्टिमन्तः सर्वेन्द्रिया दृष्टिमन्तः स्वानन्दभावे परिशान्त दृष्टिमन्तः अहन्निशं ब्रह्मणि गेरमन्तः अहन्निशं ब्रह्मणि गेरमन्

भिक्षासना दिक्षु परिभ्रमन्तः भिक्षासना दिक्षु परिभ्रमन्तः कौपीनवन्तः खलु भागवन्तः कौपी खलु भागवन्तः